नमस्ते, यक्ष प्रश्न सददर्शहतान् भ्रातृं लोकपालान् निवच्युतान् युगान्ते समनुप्राप्ते शक्रप्रतिमगौरवान् सददर्शहतान् भ्रातृं लोकपालान् निवच्युतान् युगान्ते समनुप्राप्ते शक्रप्रतिमगौरवान् विप्रकीर्णधनुर्बाणं दृष्ट्वा निहतमर्जुनं भीमसेनं यमौ चोभौ निर्विचेष्टाङ्गदायुषः सदीर्घमुष्णं निःश्वस्य शोकबाष्पपरिप्लुतः बुद्ध्या विचिन्तयामास वीराग्येन निदापिता नैषां शस्त्रप्रहारोऽस्ति पदं नेहास्ति कस्यचित् भूतं महदिदं मन्ये भ्रातरो येन मेहता एकाग्रं चिन्तयिष्यामि चिन्तयिष्यामि पीत्वा वेत्स्यामि वा जलम् नन्दी।